नमस्कारगरुडे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। काषाय शोभिकमनीयशिखानिवेशं दण्डत्रयोज्ज्वलकरं विमलोपवीतम् उद्यद्दिनेशनिभमुल्लसदूर्ध्वपुण्ड्रं रूपं तवास्तु यतिराजदृशोर्ममाग्रे। एतानि तानि भुवनत्रय पावनानि संसाररोगशकलीकरणौषधानि। जिह्वातले ममलिकानि यथा शिलायां रामानुजेति चतुराण्यमृताक्षराणि। नमः प्रणवशोभितं नभकषायकण्ठाम्बरं त्रिदण्डपरिमण्डितं त्रिविधतत्त्वनिर्वाहकं दयाञ्चितदृगञ्चलं दलितवादिवाग्वैभवं क्षमादिगुणसागरं शरणमेमि रामानुजम्। न चेद् रामानुजेत्येषा चतुराक्षरे कामवस्थां प्रपद्यन्ते जन्तवो हन्तमादृशः। पुण्याम्भोजविकासाय पापध्वान्तक्षयाय च श्रीमान्नावरभूद्भूमौ रामानुजदिवाकरः। तृणीकृतविरिञ्चादि निरङ्कुशविभूतयः रामानुजपदाम्बोज समाश्रयन् शालिनः। सत्यं सत्यं पुनः सत्यं यतिराजो जगद्गुरुः। सत्यं सत्यं पुनः सत्यं यतिराजो जगद्गुरुः। स एव सर्वलोकानां मुद्धर्ता नास्ति संशयः। काषाय शोभिकमनीयशिखानिवेशं दण्डत्रयोज्ज्वलकरं विमलोपवीतम् उद्यद्दिनेशनिभमुल्लसदूर्ध्वपुण्ड्रं रूपं तवास्तु यतिराजदृशोर्ममाग्रे। एतानि तानि भुवनत्रय पावनानि संसाररोगशकलीकरणौषधानि। जिह्वातले ममलिकानि यथा शिलायां रामानुजेति मृताक्षराणि। नमः प्रणवशोभितं नवकषायकण्ठाम्बरं त्रिदण्डपरिमण्डितं त्रिविधतत्त्वनिर्वाहकं दयाचितदृगञ्चलं दलितवादिवाग्वैभवं क्षमादिगुणसागरं शरणमेमि रामानुजम्। न चेद् रामानुजेत्येषा चतुराक्षरे कामवस्थां प्रपद्यन्ते जन्तवो हन्तमादृशः। पुण्याम्भोजविकासाय पापध्वान्तक्षयाय च श्रीमान्नावरभूद्भूमौ रामानुजदिवाकरः।
तृणीकृतविरिञ्चादि निरङ्कुशविभूतयः रामानुजपदाम्बोजः समाश्रयणशालिनः सत्यं सत्यं पुनः सत्यं यतिराजो जगद्गुरुः स एव सर्वलोकानां उद्धर्ता नास्ति संशयः.